किं नु नाम सहस्राणि जपते च पुनः पुनः यानि नामानि दिव्यानि तानि चाचस्वकेशव मत्सं कुर्मम वरहाम च वामनं च जनार्दनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं पद्मनाभं सहस्राक्षं वनमालिमहलायुधं गोवर्धनं ऋषिकेशं वैकुण्ठं पुरुषोत्तमं विश्वरूपं वासुदेवं रामं नारायणं हरिं दामोदरं श्रीधरं च वेदाङ्गगरुध्वजम् अनन्तं कृष्णगोपालं जपतो नास्ति पातकं गवामकोटिप्रदानस्य अश्वमेधशतस्य च कन्यादानसहस्राणां फलं प्राप्नोति मानव अमायं वा पौर्णमास्यं कादस्यं तथैव च सन्ध्याकाले स्मरनित्यं प्रातःकाले तथैव च मध्याह्ने च जपनित्यं सर्वपापे प्रमुच्यते। किं नु नाम सहस्राणि जपते च पुनः पुनः यानि नामानि दिव्यानि तानि चाचस्वकेशव मत्सं कुर्मम वरहाम च वामनं च जनार्दनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं पद्मनाभं सहस्राक्षं वनमालिमहलायुधं गोवर्धनं ऋषिकेशं वैकुण्ठं पुरुषोत्तमं विश्वरूपं वासुदेवं रामं नारायणं हरिं दामोदरं श्रीधरं च वेदाङ्गगरुध्वजम् अनन्तं कृष्णगोपालं जपतो नास्ति पातकं गवामकोटिप्रदानस्य अश्वमेधशतस्य च कन्यादानसहस्राणां फलं प्राप्नोति मानव अमायं वा पौर्णमास्यं कादस्यं तथैव च सन्ध्याकाले स्मरनित्यं प्रातःकाले तथैव च मध्याह्ने च जपनित्यं सर्वपापे प्रमुच्यते। किं नु नाम सहस्राणि जपते च पुनः पुनः यानि नामानि दिव्यानि तानि चाचस्वकेशव मत्सं कुर्मम वरहाम च वामनं च जनार्दनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं पद्मनाभं सहस्राक्षं वनमालिमहलायुधं गोवर्धनं ऋषिकेशं वैकुण्ठं पुरुषोत्तमं विश्वरूपं वासुदेवं रामं नारायणं हरिं दामोदरं श्रीधरं च वेदाङ्गगरुध्वजम् अनन्तं कृष्णगोपालं जपतो नास्ति पातकं गवामकोटिप्रदानस्य अश्वमेधशतस्य च कन्यादानसहस्राणां फलं प्राप्नोति मानव अमायं वा पौर्णमास्यं कादस्यं
तथैव च सन्ध्याकाले स्मरनित्यं प्रातःकाले तथैव च मध्याह्ने च जपनित्यं सर्वपापे प्रमुच्यते। किं नु नाम सहस्राणि जपते च पुनः पुनः यानि नामानि दिव्यानि तानि चाचस्व केशव। मत्सं कुर्मं वराहं च वामनं च जनार्दनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं पद्मनाभं सहस्राक्षं वनमालिमहलायुधं गोवर्धनं ऋषिकेशं वैकुण्ठं पुरुषोत्तमं विश्वरूपं वासुदेवं रामं नारायणं हरिं दामोदरं श्रीधरं च वेदाङ्गगरुध्वजम् अनन्तं कृष्णगोपालं जपतो नास्ति पातकं गवामकोटिप्रदानस्य अश्वमेधशतस्य च कन्यादानसहस्राणां फलं प्राप्नोति मानव। अमायं वा पौर्णमास्यं कादस्यं तथैव च सन्ध्याकाले स्मरनित्यं प्रातःकाले तथैव च मध्याह्ने च जपनित्यं सर्वपापे प्रमुच्यते। किं नु नाम सहस्राणि जपते च पुनः पुनः यानि नामानि दिव्यानि तानि चाचस्व केशव। मत्सं कुर्मं वराहं च वामनं च जनार्दनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं पद्मनाभं सहस्राक्षं वनमालिमहलायुधं गोवर्धनं ऋषिकेशं वैकुण्ठं पुरुषोत्तमं विश्वरूपं वासुदेवं रामं नारायणं हरिं दामोदरं श्रीधरं च वेदाङ्गगरुध्वजम् अनन्तं कृष्णगोपालं जपतो नास्ति पातकं गवामकोटिप्रदानस्य अश्वमेधशतस्य च कन्यादानसहस्राणां फलं प्राप्नोति मानव। अमायं वा पौर्णमास्यं कादस्यं तथैव च सन्ध्याकाले स्मरनित्यं प्रातःकाले तथैव च मध्याह्ने च जपनित्यं सर्वपापे प्रमुच्यते। किं नु नाम सहस्राणि जपते च पुनः पुनः यानि नामानि दिव्यानि तानि चाचस्व केशव। मत्सं कुर्मं वराहं च वामनं च जनार्दनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं पद्मनाभं सहस्राक्षं वनमालिमहलायुधं गोवर्धनं ऋषिकेशं वैकुण्ठं पुरुषोत्तमं विश्वरूपं वासुदेवं रामं नारायणं हरिं दामोदरं श्रीधरं च वेदाङ्गगरुध्वजम् अनन्तं कृष्णगोपालं जपतो नास्ति पातकं गवामकोटिप्रदानस्य
अश्वमेधशतस्य च कन्यादानसहस्राणां फलं प्राप्नोति मानव अमायं वा पौर्णमास्यां कादस्यां तथैव च सन्ध्याकाले स्मरनित्यं प्रातःकाले तथैव च मध्याह्ने च जपनित्यं सर्वपापे प्रमुच्यते। किं नु नाम सहस्राणि जपते च पुनः पुनः यानि नामानि दिव्यानि तानि चाचस्व केशव मत्सं कुर्मं वराहं च वामनं च जनार्दनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं पद्मनाभं सहस्राक्षं वनमालिमहलायुधं गोवर्धनं ऋषिकेशं वैकुण्ठं पुरुषोत्तमं विश्वरूपं वासुदेवं रामं नारायणं हरिं दामोदरं श्रीधरं च वेदाङ्गगरुध्वजम् अनन्तं कृष्णगोपालं जपतो नास्ति पातकं गवामकोटिप्रदानस्य अश्वमेधशतस्य च कन्यादानसहस्राणां फलं प्राप्नोति मानव अमायं वा पौर्णमास्यां कादस्यां तथैव च सन्ध्याकाले स्मरनित्यं प्रातःकाले तथैव च मध्याह्ने च जपनित्यं सर्वपापे प्रमुच्यते। किं नु नाम सहस्राणि जपते च पुनः पुनः यानि नामानि दिव्यानि तानि चाचस्व केशव मत्सं कुर्मं वराहं च वामनं च जनार्दनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं पद्मनाभं सहस्राक्षं वनमालिमहलायुधं गोवर्धनं ऋषिकेशं वैकुण्ठं पुरुषोत्तमं विश्वरूपं वासुदेवं रामं नारायणं हरिं दामोदरं श्रीधरं च वेदाङ्गगरुध्वजम् अनन्तं कृष्णगोपालं जपतो नास्ति पातकं गवामकोटिप्रदानस्य अश्वमेधशतस्य च कन्यादानसहस्राणां फलं प्राप्नोति मानव अमायं वा पौर्णमास्यां कादस्यां तथैव च सन्ध्याकाले स्मरनित्यं प्रातःकाले तथैव च मध्याह्ने च जपनित्यं सर्वपापे प्रमुच्यते। किं नु नाम सहस्राणि जपते च पुनः पुनः यानि नामानि दिव्यानि तानि चाचस्व केशव मत्सं कुर्मं वराहं च वामनं च जनार्दनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं पद्मनाभं सहस्राक्षं वनमालिमहलायुधं गोवर्धनं ऋषिकेशं वैकुण्ठं पुरुषोत्तमं विश्वरूपं वासुदेवं रामं नारायणं हरिं दामोदरं श्रीधरं च
वेदाङ्गगरुध्वजम् अनन्तं कृष्णगोपालं जपतो नास्ति पातकम् गवामकोटिप्रदानस्य अश्वमेधशतस्य च कन्यादानसहस्राणां फलं प्राप्नोति मानव अमायं वा पौर्णमास्यं कादस्यं तथैव च सन्ध्याकाले स्मरनित्यं प्रातःकाले तथैव च मध्याह्ने च जपनित्यं सर्वपापे प्रमुच्यते किं नु नाम सहस्राणि जपते च पुनः पुनः यानि नामानि दिव्यानि तानि चाचस्व केशव मत्सं कुर्मं वराहं च वामनं च जनार्दनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं पद्मनाभं सहस्राक्षं वनमालिमहलायुधं गोवर्धनं ऋषिकेशं वैकुण्ठं पुरुषोत्तमं विश्वरूपं वासुदेवं रामं नारायणं हरिं दामोदरं श्रीधरं च वेदाङ्गगरुध्वजम् अनन्तं कृष्णगोपालं जपतो नास्ति पातकम् गवामकोटिप्रदानस्य अश्वमेधशतस्य च कन्यादानसहस्राणां फलं प्राप्नोति मानव अमायं वा पौर्णमास्यं कादस्यं तथैव च सन्ध्याकाले स्मरनित्यं प्रातःकाले तथैव च मध्याह्ने च जपनित्यं सर्वपापे प्रमुच्यते किं नु नाम सहस्राणि जपते च पुनः पुनः यानि नामानि दिव्यानि तानि चाचस्व केशव मत्सं कुर्मं वराहं च वामनं च जनार्दनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं पद्मनाभं सहस्राक्षं वनमालिमहलायुधं गोवर्धनं ऋषिकेशं वैकुण्ठं पुरुषोत्तमं विश्वरूपं वासुदेवं रामं नारायणं हरिं दामोदरं श्रीधरं च वेदाङ्गगरुध्वजम् अनन्तं कृष्णगोपालं जपतो नास्ति पातकम् गवामकोटिप्रदानस्य अश्वमेधशतस्य च कन्यादानसहस्राणां फलं प्राप्नोति मानव अमायं वा पौर्णमास्यं कादस्यं तथैव च सन्ध्याकाले स्मरनित्यं प्रातःकाले तथैव च मध्याह्ने च जपनित्यं सर्वपापे प्रमुच्यते।